रामं राजीवलोचनं जाणपणिनक्तं चरान्तकं कलिल्या जगत्तरातुमार्गभूतमजं विभुं रामरक्षां पठेत् विराज्यः पापग्नि सर्वकामदां शिरो मे राघवः पातु बालं दशरथात्मजः कौसल्ययुगशौ पातु विश्वामित्रप्रियंशति प्राणं पातु मत्त्राता मुखं सौमित्री वत्सला जीवा विद्यानिधि पातु कंठं भरतवन्दितः स्कन्दो दिव्यायुधः पातु भुजो अग्नेशकार्मुकः करौ सीतापति पातु हृदयं जामिति किञ्चित् मध्यं पातु करध्वंसी नाहं जामभद्राशयः सुग्रीवेश कटि पातु श्रीधनी हनुमत्प्रभुषित पातु जंगे दशमुखान्तकः पादभीषण एतां रामबलोपेतां रक्षाम्यः सुकृतपटे सचिरायुः सुखी पुत्री विजयिनी भवेत् पातालभूतल व्योमचारिण समुद्रचारिणः न दृष्टुमपि शक्तास्ति रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरण नरो न लिप्यते पापैर्मुक्तिं च वन्दति जगज्जयत्रैकमनेत्रेण रामनामं विरीक्षितं यः कण्ठे धारयेस्तस्य करस्थः सर्वसिद्ध्यः वज्रपिञ्जरनावेदं यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने रामरक्षाभिमापरः तथा लिखितवान् प्रातः ब्रह्मबुद्धकौशिकः आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामः त्रिलोकानां रामः श्रीमान्तनः प्रभुः तरुणो रूपसम्पन्नो सुकुमारो महाबलो पुण्डरीकविशालाक्षो श्रीकृष्णाजिराम्बरो मूलमूलाक्षीणो दान्तो तापसो ब्रह्मचारिणो पुत्र दशरथस्येतो भ्रातरो रामलक्ष्मणो शरण्यो सर्वसत्त्वानां श्रेष्ठो सर्वधनुष्टमतां रक्षात्मनियन्त्रारो त्रेतां नो रघुत्तमो आद्यसज्ज धनुषाविषुस्पृशा वक्ष्याशुभेर्दिघ्नो रक्षणाय मां रामलक्ष्मणागुप्तः पति सदैव गच्छताम् नन्दकवचे खड्गी चापबाणधरो युवा दक्षिण मनोरथान्नशराम पातु लक्ष्मणः नन्दकवचे खड्गी चापबाणधरो युवा दक्षिण मनोरथान्नशराम पातु लक्ष्मणः रामो दशरथी शूरो लक्ष्मणनुचरो बली साधु दशरथ पुरुषः पूर्ण कौशल्यो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराण पुरुषोत्तमः जानकी वल्लभः श्रीमान् प्रमेय प्रभाक्रमः इत्येतानि जपन् नित्यं मद्भक्तः श्रद्धावान्ति अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्लभदश्यामं पद्माक्षं पितवासनं तुमन्तिं नामं विदुर्वयेन ते संसारिणो नरः रामं रामलक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुदस्थं करुणानवरं गुणनिधिं प्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तिमूर्तिं वन्दे लोकभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः श्रीराम राम रघुनंदन राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रण